अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी कृतवान् प्रगति इति व्यवस्थायाः 53तमस्य उपवेशनस्य अध्यक्षताम्। नवराज्येषु 30,000 कोटितः अधिकमूल्यस्य विकासपरियोजनानां समाचरितं गता समीक्षा। समयसीमानुगुणं परियोजनानां शीघ्रसमाधानाय गुणवत्ता निश्चयनार्थं च प्रदत्तं गतम् अत्र बलम्। रक्षाबन्धनपर्वणः प्राक् अद्य दिल्लीवासिभ्यः सहस्रशः महिलाभ्यः प्रदास्यते लक्ष्मीयोजनायाः प्रथमं पुटकम्। आर्थिकरूपेण वञ्चितवर्गस्य महिलाः प्रतिमासम् अवाप्स्यन्ति 2,500 रूप्यकात्मिकीं वित्तीयां सहायताम्। वित्तमन्त्रिपदासीना निर्मला सीतारमणः टोरंटो नगरं प्राप्तवती। प्रथमे भारत कैनेडा आर्थिक वित्तीय संवाद सम्मेलने भवेत् उपस्थिता असौ। अत्र सम्मेलने प्रमुखाणां समवायानां कार्यकारी प्रमुखैः वरिष्ठैः प्रतिनिधिभिः अथ निवेशोपवेशने करिष्यति असौ सहभागिताम्। अरुणाचल प्रदेश, असम, मेघालय, उत्तर प्रदेश, उत्तराखंड, बिहार, छत्तीसगढ़, पूर्ववर्ती राजस्थान राज्येषु अद्य तीव्र वृष्टिपरम् अनुमानम्। आगामि दिनद्वयं यावत् दिल्ल्यां मेघावरणं स्यात् अवलोकितं गतम्। तावत् मन्दवृष्टेः अपि अस्ति सम्भावना। होर्मुज़् इति विषये ईरान ओमान देशयोः विदेशमन्त्रिणां मध्ये तेहरान नगरे समाचरिता मन्त्रणा। पोतानां सारल्येन आवागमनमुद्दिश्य अस्थायि मार्गनिर्माणे अथ विस्फोटकसुरङ्गाणाम् अपसारणे प्रकटितं गता अत्र सहमतिः। अपि च कोलंबो निकषप्रतियोगितायाः चतुर्थे दिने अद्य भारतं सम्मुखीकरिष्यति श्रीलङ्कादलम्। तावत् क्रीडाक्रमे स्वस्थानं परित्रातुं श्रीलङ्कादलं निकषा 39 धावनाङ्कानाम् अस्ति आवश्यकता। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ली स्थिते सेवातीर्थे प्रगति इत्येतस्य 53तमस्य व्यवस्थापरस्य उपवेशनस्य अध्यक्षतां कृतवान्। प्रगतिः प्रशासनस्य तादृशी व्यवस्था अस्ति यस्याः माध्यमेन बृहत्तमानां परियोजनानां प्रगतेः अथ नीतिगतानां प्रकरणानां साक्षात् रीत्या समीक्षा समाचरति। एतस्मिन् उपवेशने प्रधानमन्त्री रेलमार्ग विद्युत् क्षेत्रैः सम्बद्धानां 6 प्रमुखाणाम् आधारभूतसंरचना परियोजनानां समीक्षां कृतवान्। एताः परियोजनाः 9 राज्येषु विस्तृताः सन्ति। अथ समीक्षा मन्त्रणावधौ परियोजनानां समयसीमा विषये, विभिन्नाभिकरणानां मध्ये समन्वये, लम्बितप्रकरणानां शीघ्रमेव समाधाने विशेषतया चर्चा समाचरितं गता। अत्रान्तरे प्रधानमन्त्री मोदी कथितवान् यत् सर्वेषां क्षेत्रगतानां समस्यानाम् अथ कार्याणां समाधानाय प्रविधेः प्रयोगः कर्तव्यः, येन कार्याणि समीचीनानि अथ शीघ्रं सम्पादितानि भवेयुः। दिल्ली प्रशासनम् अद्य दिल्ली लक्ष्मी योजनायाः अन्तर्गतं दिल्लीवासिभ्यः सहस्रशः महिलाभ्यः तत्र लक्ष्मी योजनायाः प्रथमं पुटकं प्रदास्यते। योजनायाः अनुगुणम् आर्थिकरूपेण वञ्चितवर्गस्य महिलाः प्रतिमासं तत्र 2,500 रूप्यकात्मिकीं वित्तीयां सहायतां प्राप्स्यन्ति। अवधेयं यत् लक्ष्मी योजना गतवर्षे दिल्ली निर्वाचने भाजपा इत्येतत् दलस्य मुख्यः निर्वाचनसङ्कल्पः आसीत्। प्रशासनेन एतदर्थं 51 कोटि रूप्यकात्मिकं तत्र धनम् आवण्टितम् आसीत्। तत्रैव गृहमन्त्री अमितशाहः गतदिने नवदिल्ल्याम् आयोजितस्य राष्ट्रियसुरक्षारणनीतिसम्मेलनस्य समापनसत्रं सम्बोधितवान्। असौ कथितवान् यत् विकसितभारतस्य लक्ष्यावाप्तये सुदृढान्तरिकसुरक्षा अत्यन्तम् आवश्यकी अस्ति। गृहमन्त्री कथितवान् यत् प्रतिक्षेत्रम् अग्रणीत्वं भजेत। एतदर्थं देशस्य आन्तरिकसुरक्षाव्यवस्था इतोपि सुदृढा करणीया भविष्यति।
तत्र अमितशाहः राष्ट्रियसुरक्षारणनीतिसम्मेलनं भविष्यस्य समाह्वानानाम् अभिज्ञानपरं मञ्चं प्रतिपादितवान्। असौ उक्तवान् यत् आगामि 15-20 वर्षाणां सुरक्षासमाह्वानानि ध्यात्वा रणनीतेः निर्माणं कर्तव्यं भविष्यति। अमितशाहः एतदपि विज्ञापितवान् यत् अग्रिमे एकवर्षावधौ न्यायसंहितात्रयस्य सर्वतः क्रियान्वयनं करिष्यते। एतेन आपराधिकप्रकरणानां त्वरितसमाधानं तत्र सहायताम् अवाप्स्यते। वित्तमन्त्रिपदासीना निर्मला सीतारमणः इत्येषा केनडादेशस्य टोरंटो नगरं प्राप्तवती। असौ तत्र प्रथमे भारत-केनडा आर्थिक-वित्तीय-संवाद-सम्मेलने उपस्थिता भवेत्। तत्र च सम्मेलने प्रमुखाणां समवायानां कार्यकारिप्रमुखैः वरिष्ठैः प्रतिनिधिभिः अथ निवेशोपवेशने तत्र सहभागितां करिष्यति। राजधान्यां नवदिल्ल्यां देशस्य समेषां कृषिविश्वविद्यालयानां कुलपतीनाम् अथ भारतीयकृष्यनुसन्धानपरिषदः निदेशकानां 36तमस्य वार्षिकसम्मेलनस्य कृषिमन्त्री शिवराजसिंहचौहानः उद्घाटनं कृतवान्। एतस्मिन् अवसरे कृषिराज्यमन्त्रिणौ रामनाथठाकुरः अथ भागीरथचौधरी इत्यसौ उपस्थितौ आस्ताम्। एतस्मिन् कार्यक्रमे कृषिमन्त्री शिवराजसिंहचौहानः कथितवान् यत् प्रधानमन्त्री नरेन्द्र मोदी देशस्य समक्षं विकसितभारतस्य यल्लक्ष्यं संस्थापितवान् तस्य कृते कृषिक्षेत्रम् अत्यन्तं हि महत्त्वपूर्णां भूमिकां निभालयेत् इति। भारत-कम्बोडिया देशयोः मिथः तृतीयस्य संयुक्तकार्यसमूहस्य उपवेशनं सफलतापूर्वकं सम्पन्नताङ्गतम्। कम्बोडिया देशस्य राजधान्यां नोम पेन् नगरे आयोजिते उपवेशने व्यापार-निवेशपरं विषयमाधृत्य विचारविमर्शः सञ्जातः। उपवेशनस्य सहाध्यक्षता भारतस्य वाणिज्योद्योगमन्त्रालयस्य वाणिज्यविभागस्य संयुक्तसचिवेन अमित वर्मा इत्येतेन अथ कम्बोडिया देशस्य वाणिज्यमन्त्रालयस्य अन्ताराष्ट्रियव्यापारस्य महानिदेशकेन लोंग केम्विचेत् इत्येतेन कृता। राष्ट्रीय स्वयंसेवक संघस्य सरसंघचालकः डॉक्टर मोहन भागवतः संयुक्तराज्य अमेरिका देशं सम्प्राप्तवान्। तत्र असौ ऑगस्ट मासस्य 29 दिनाङ्के न्यूयॉर्क सिटी इत्यत्र यूनिवर्सल बन्नेस् सेलिब्रेशन् इत्येतस्मिन् कार्यक्रमे स्ववक्तव्यं प्रकाशयेत्। कार्यक्रमः हि एषः संयुक्तराज्य अमेरिका देशस्य संघटनेन AHEAD फोरम इत्येतेन आयोज्यमानम् अस्ति। एतस्मिन् हि कार्यक्रमे संयुक्तराज्य अमेरिका देशस्य विभिन्नानां क्षेत्राणां हिन्दू संघटनानां सांस्कृतिक सामाजिक संस्थानां प्रतिनिधयः अथ प्रवासी भारतीयाः सम्मिलिताः भवेयुः इत्यस्ति सम्भावना। कार्यक्रमस्य उद्देश्यं सामाजिकैक्यभावस्य पारस्परिकसद्भावस्य अथ वसुधैव कुटुम्बकम् इत्येतस्य भावनायाः संवर्धनम् इति अस्ति। ऋतुविज्ञान विभागेन अरुणाचल प्रदेश, असम, मेघालय, उत्तर प्रदेश, उत्तराखंड, बिहार, छत्तीसगढ़, पूर्ववर्ती राजस्थान राज्येषु अद्य तीव्रवृष्टिपरम् अनुमानं प्रकटितमस्ति। विभागेन सूचितं यत् आगामि दिनद्वयं यावत् दिल्ल्यां मेघावरणम् अवलोकितं स्यात्। तावत् मन्दवृष्टेः अपि संभावना अनुमिता अस्ति। ओमान देशस्य विदेशमन्त्री बद्र अल बुसैदी इत्येषः तेहरान नगरे स्वीयम् ईरान देशीयं समकक्षम् अब्बास अराघची इत्येतं मिलितवान्। अत्रान्तरे पोतानां सारल्येन आवागमनम् उद्दिश्य अस्थायिमार्गनिर्माणे अथ विस्फोटकसुरङ्गाणाम् अपसारणे नेतृद्वयेन सहमतिः प्रकटिता। कोलंबो निकषप्रतियोगितायाः चतुर्थे दिने अद्य भारतं श्रीलङ्कादलं सम्मुखीकरिष्यति। एतस्मिन् क्रीडाक्रमे स्वस्थानां परित्रातुं तत्र श्रीलङ्कादलं निकषा 39 धावनाङ्कानाम् आवश्यकता अस्ति इत्यवधेयम्। अद्य ओणम् इति लोकपर्व परिपाल्यमानमस्ति। केरलं राज्ये एतस्मिन् लोकपर्वणि नवसस्यानाम् आगमने प्रकृतिं प्रति कृतज्ञताज्ञापनं भवति। ओणम् इति पर्व समृद्धसंस्कृतेः अथ पारस्परिकसौहार्दस्य उत्सवः अस्ति इति अवधेयम्।
संस्कृतवार्तायां स्वामी समर्पणानंद वैदिक शोध संस्थानस्य अथ लखनऊ नगरे स्थितस्य उत्तरप्रदेश संस्कृत संस्थानस्य संयुक्ते तत्वावधाने विश्वप्रसिद्धे गुरुकुले प्रभाताश्रमे द्विदिवसीया अखिल भारतीया वैदिक शोध संगोष्ठी समायोजितं गता। शोध संगोष्ठ्याः विषयः आसीत् वैदिक वाङ्मयस्य आलोके पंचपरिवर्तन सिद्धान्ताः इति। एतस्यां संगोष्ठ्यां भारतस्य 13 विश्वविद्यालयानां तदीयाङ्गभूतानां महाविद्यालयानाम् अथ शैक्षिक शोध संस्थानानां विद्वांसः शोधार्थिनः वेदान् राष्ट्रं च आधारत्वेन सन्धार्य कुटुम्ब प्रबोधन समरसता नागरिक कर्तव्य पर्यावरण संरक्षणादि विषयान् चिन्तितवन्तः। कार्यक्रमे गुरुकुलस्य कुलाधिपतिः स्वामी विवेकानंद सरस्वती कथितवान् यत् सर्वैः अपि वेदादिशास्त्राणां निरन्तरं स्वाध्यायः कर्तव्यः, राष्ट्रं केन्द्रीकृत्य शोधलेखनादिकार्याणि च कर्तव्यानि। अत्रान्तरे विश्वविद्यालयानां कुलपतयः, संस्कृतविभागस्य अध्यक्षाः अथ शताधिकशोधच्छात्राः उपस्थिताः अभवन्। तावत् संस्कृत सप्ताहः साम्प्रतम् आचर्यमाणः अस्ति। एतदनु नवदिल्ली स्थितस्य राजेन्द्रनगरस्य आर्यसमाजस्य अथ हरिद्वारस्य गुरुकुल कांगड़ी विश्वविद्यालयस्य संयुक्ते तत्वावधाने राष्ट्रिय वैदिक संगोष्ठी आयोजितं गता। एतस्यां संगोष्ठ्यां देशस्य विभिन्न विश्वविद्यालयानां महाविद्यालयानाम् अथ शोध संस्थानानां विद्वांसः, आचार्याः, शोधकर्तारः, शिक्षाविदः अथ प्रतिभागिनः सहभागितां कृतवन्तः। एतस्याः संगोष्ठ्याः मुख्योद्देश्यं वैदिक ज्ञानपरम्परायाः, भारतीय संस्कृतेः, संस्कृतस्य, शिक्षायाः, दर्शनस्य अथ सनातनचिन्तनस्य विविधायामेषु गम्भीरस्य अथ सार्थकस्य विमर्शस्य संवर्धनम् इति आसीत्। एतस्मिन् कार्यक्रमे प्रस्तुतानां शोधपत्राणां माध्यमेन विद्वांसः विभिन्नविषयेषु स्वशोधपरकविचारान् प्रस्तुतवन्तः। देशस्य विभिन्न विश्वविद्यालयेभ्यः, महाविद्यालयेभ्यः, शोधसंस्थानेभ्यः च समागतानां विद्वज्जनानां, शोधकर्तॄणाम् अथ प्रतिभागिनां सहभागिता आयोजनं राष्ट्रियस्वरूपम् इति प्रदत्तवती। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।